प्रार्थनां करोतु। न्यायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रोत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरदिवं तौष्टूयमानोऽप्य गुणो विभुर्विजयतेतराम्। अस्तु, इदानीम् अस्माकं ह्रस्वस्य पितिकृति तुक् इति सूत्रं वयम् आरब्धवन्तः। ततः वयम् अग्रे गच्छामः। तत्र इति स्तु शास व्र द्र जुषः क्यप् इति सूत्रं दृष्टम् अस्माभिः। तदनन्तरं ह्रस्वस्य पितिकृति तुक् इति तदानुषङ्गिकं सूत्रम् इदानीम् अस्माकं चर्चायाम् अस्ति। तत्र वयम् इत्यः इति रूपं अपि कृतवन्तः। तदनन्तरम् इदानीम् अग्रिम धातूनां चर्चा इदानीम् अग्रे क्रियते। अर्थात् एति इति अभवत्। एति इति इण् धातोः विषये तत्र प्रतिपादितं। तदनन्तरं पुनः स्तुत्यः इति द्वितीयं रूपं तत्र दत्तं। द्वितीयं रूपं स्तुत्यः इति अस्ति। स्तुत्यः इत्यत्र वयं जानीमः तत्र विशेषतया तत्र किमपि द्रष्टव्यं नास्ति। किमर्थम् इत्युक्ते यथा पूर्वं वयं तत् कर्तुं शक्नुमः, तथापि धातुपरिचयार्थं तत्र किञ्चित् वयं पश्यामः। धातोः परिचयं कृत्वा वयम् अग्रे गच्छामः। तत्र प्रक्रिया तु सरला अस्ति। तत्र इत्यः इव स्तुत्यः इति रूपं भवति। स्तुत्य स्तु धातु भवति। तत्र ष्टुञ् इति धातु मूलतः धातु अस्ति। मूलतः धातु अस्ति स्तु इति। ष्टुञ् स्तुतौ इति धातु अस्ति। ष्टुञ् धातु भवति। धात्वादेः शः तत्र सः भवति। तेन कारणेन तत्र स भवति। यदि सकारः भवति चेत् तदनुबन्धि तत्र पार्श्वे यः टकारः भवति सः तकारः भवति इति तत्र स्तु इति स्तुतौ इत्यर्थे अस्ति। तत्र उभयपदी धातु अस्ति। ष्टुञ् नित् अस्ति खलु। नित् अस्ति इति कृत्वा उभयपदी। यदा ये धातवः नित् भवन्ति स्वरितनितः कर्तृभिप्राये क्रियाफले इति नियमः। तदनुसारं नित् धातवः उभयपदी भवति। तर्हि अत्र उभयपदी अस्ति। स्तवीति स्तौति स्तुतः स्तुवीतः इत्यादि रूपाणि सन्ति। स्तुते स्तुवीते स्तुवादे इत्यादि रूपाणि भवन्ति। तर्हि एवं धातुविशेषः। तथा तर्हि स्तु इति धातोः तत्र किं भवति? स्तुत्यः इति रूपं भवति। तत्र स्तु इति भवति। स्तु इत्यस्मात् किं भवति? स्तु तस्मात् किं भवति? क्यप् क्यप् भवति। क्यप् इत्युक्ते अत्र या भवति। क्यप् इति या भवति। तदनन्तरं पुनः तत्र स्तु इति भवति। तुकागमः भवति। तुकागमः भवति। या भवति। अभवत् रूपं भवति। एतावदेव अस्ति। तद् अत्यन्त सरला प्रक्रिया। पूर्वं वयं कृतवन्तः तदेव अत्रापि स्मरणीयम् अस्ति। एवं रूपं भवति। स्तुत्य इति भवति। तत्र पुनः सुप्रते प्रथमा एकवचने कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञा। प्रथमा एकवचने सुप्रत्यये ऋत्वे विसर्गे स्तुत्यः इति रूपं भवति। तत्र अत्यन्तं सरलम् इति वयम् अग्रे गच्छामः। तदनन्तरं पुनः तत्र एवमस्ति। शास धातु तत्र पुनः चर्चायामस्ति। शास धातु तत्र शास धातोः किं भवति? तत्र वयं पश्यामः। प्रथमं धातुं पश्यामः। शास धातु तत्र शास इति धातु भवति। शासु धातोः शिष्यः इति रूपं भवति। शासु अनुशिष्टौ इति तत्र अस्ति। तत्र पश्यामः वयं। शासु अनुशिष्टौ इति धातु भवति। एकनिमेषः वयं धातुपाठं पश्यामः।
शासु अनुशिष्टौ इति धातु इदानीं भवतां पुरतः दृश्यते। मूलधातु अस्ति शासु इति अनुनासिकान्त तत्र अस्ति इत्यस्ति। परस्मैपदी धातु अस्ति। तत्र शास्ति शिष्टः शासति इति सिद्धरूपं भवति। तत्र शास अनुशिष्टौ इति शिष्यः इति तत्र रूपं भवति। तत्र शास अनुशिष्टौ इति तत्र भवति। तत्र एक वैशिष्ट्यं नाम एतस्य धातोः तत्र इतोपि एकं सूत्रम् अस्माभिः द्रष्टव्यं भवति। तत्र शास इदं हलोः इति एकं सूत्रमस्ति। शास इदं हलोः इति एकं सूत्रमस्ति। तेन सूत्रेण तत्र आकारस्य स्थाने इकारः आदेशः भवति। तत्र वयम् एकवारं पश्यामः। शास इदं हलोः इति सूत्रं पश्यतु। शास इदं हलोः इति सूत्रं षष्ठाध्यायस्य चतुर्थपादस्य 34तमं सूत्रं। तत्र शास इदं हलोः इति सूत्रमस्ति। तेन सूत्रेण किं भवति इत्युक्ते शासः उपधायाः इकारादेशः भवति। अङि परतः हलादौ च किङिति इति हलादिप्रत्यये परे अथवा तत्र हलादौ च तदनन्तरं कित् इदानीम् अत्र विषयः अस्ति कित् ङित् प्रत्यये परे इति वयं स्वीकुर्मः। तावदेव इदानीं द्रष्टव्यं। शासधातोः उपधायाः इकारादेशः भवति इति नियमः। शासधातोः उपधायाः इकारादेशः भवति। तत्र एवमस्ति कित् ङित् परे इति वयम् इदानीं स्वीकुर्मः। तावत् इदानीं पश्यामः। अङ्गप्रत्यये परे इत्यादि अस्ति। अस्तु नाम तत्र शास इदं हलोः इति सूत्रेण तत्र किं भवति उपधा आकारस्य स्थाने इकारः आदेशः भवति। इकारः आदेशः भवति चेत् तत्र एवम् अस्ति धातु शास इति भवति। शास धातोः केप् प्रत्ययः भवति। शास धातु केप् प्रत्ययः भवति। तत्र शास धातोः पुनः तत्र किं भवति तत्र केप् प्रत्ययस्य अनुबन्धलोपे यकारः भवति अवशिष्यते। तदनन्तरं पुनः इदानीं पश्यतु अत्र शास धातोः उपधा मध्ये यः अकारः अस्ति तस्य अकारस्य स्थाने किं भवति शास इदं हलोः इति सूत्रेण कौमुद्यां तत्सूत्रं दत्तमस्ति। भवन्तः अत्र द्रष्टुं शक्नुवन्ति। अत्र अस्ति शास इदं हलोः इति सूत्रम् अत्र दत्तमस्ति। एतदेव सूत्रमस्ति। शास इदं हलोः इति सूत्रेण तत्र किं भवति सकारस्य स्थाने तत्र यथा तत्र अकारस्य स्थाने तत्र किं भवति इकारादेशः भवति। तर्हि शीस या इति भवति तत्र एवं भवति। तदनन्तरं शास इदं हलोः इति शिसया इति भवति। तत्र पुनः अत्र तुकागमस्य विषयः न भवति। तत्र ह्रस्वविषयः तु नास्ति। तत्र ह्रस्वस्य पितिकृति तुक् इति अस्ति। अत्र ह्रस्वान्तः तु नास्ति। अत्र तु हलन्तशब्दः हलन्तधातुः अस्ति। हलन्तधातुः अस्ति इति कृत्वा अत्र तुकागमविषयः तु अत्र न भवति। केप् भवति। अनन्तरं पुनः इदानीं शसि वसि घसीनां च इति एकं सूत्रमस्ति। मूर्धन्यविधायकं सूत्रं शसि वसि घसीनां च इति सूत्रेण तत्र सकारस्य स्थाने भवन्तः तद् सूत्रं किमस्ति शसि वसि इति घसीनां शासि क्षम्यतां शासि इति भवति। शासि इति करणीयं भवति। पश्यतु शासि वसि घसीनां च इति सूत्रमस्ति। शासि वसि घसीनां च इति सूत्रम्। इण्कोः शासि वसि घसीनां च अपतान्तस्य सह मूर्धन्यादेशः इति मूर्धन्यादेश विधायकं सूत्रम् अष्टमाध्याये भवति। यदा पूर्वमेव उक्तवान् षत्व नत्व इति विषये वयं कदाचित् पुनः एकवारं एक भिन्नं वर्गं वयं कुर्मः। नत्व विषये अनन्तरं षत्व विषये तत्र बहूनि सूत्राणि सन्ति। बहवः नियमाः सन्ति। तत्र तेषु विषये इदानीम् अहं तत्र चर्चां कर्तुं न शक्नोमि। यदा कदाचित् वयं पुनः कदाचित् तस्मिन् विषयं स्वीकृत्य विशेषतया पृथक् वयं तस्मिन् विषये चर्चां कुर्मः। तत्र पश्यतु इदानीं तेन किं भवति
इदानीं एवं भवति शिष्य इति रूपं भवति सकारस्य स्थाने षकारः भवति षकारः भूत्वा वर्णमेलने तत्र शिष्य इति शब्दः भवति शिष्य तस्मात् पुनः सुप्रत्यये ऋत्वे विसर्गे शिष्यः इति रूपं भवति शिष्यः इति रूपं भवति एवं तत्र अनुशासितुं योग्यः इत्यर्थः शिष्यः इत्युक्ते अनुशासितुं योग्यः इत्यर्थे शिष्यः इति धातोः अर्थः शस शासु अनुशिष्टौ इति अस्ति खलु अनुशिष्टौ इति अनुशासितुं योग्यः इत्यर्थे तत्र एवं प्रयोगः भवति अस्तु नाम अग्रे गच्छामः तत्र पुनः अग्निचास इदं हलोः इति उक्तं तत्र इदानीं पश्यतु तत्र एतत् अभवत् इत्यः स्तुत्यः शास इदं हलोः इति शिष्यः इति अभवत् इदानीम् अग्रिमधातुः अस्ति अस्माभिः किं सूत्रं द्रष्टव्यमस्ति एतत् सूत्रं द्रष्टव्यमस्ति कारण एतस्यैव विवरणं चलति तन्मध्ये आनुषङ्गिकं ह्रस्वस्य पितिकृति तुक् आगतमस्ति तर्हि एति अभवत् स्तु अभवत् शास अभवत् अग्रिमधातुः अस्ति वृ इति धातुः अस्ति वृ विषये वदति वृ धातोः तत्र एवं पूर्वमपि अस्माभिः चर्चा कृता अस्ति तत्र वृ धातोः एवमस्ति तत्र धातुद्वयं भवति तत्र वृ इति वृङ्गधातुः अपि अस्ति वृञ्जवर्णे इति अस्ति तदनन्तरं पुनः वृङ्गसम्भक्तौ इति धातुद्वयमस्ति वृञ्जवर्णे अनन्तरं वृङ्ग तत्र आचार्यः कथयति अत्र एतत् धातुद्वयमस्ति तर्हि आचार्यस्य कथनमस्ति वृ इति वृञः ग्रहणं न वृङ्गः ग्रहणम् इति अस्ति वृ इति वृञः ग्रहणं करणीयं न तु वृङ्गः करणीयम् इति तर्हि वृञः करणीयम् इति अस्ति तर्हि तत्र स्वादिगणे यः वृञ अस्ति तद् वृञ्जवर्णे इति अस्ति वृङ्ग नास्ति तेन एतत् स्वीकर्तव्यम् अस्माभिः वृञ्जवर्णे इति तत्र वृणोति इति भवति तत्र वृञ्जवर्णे इति तत्र वृङ्गसम्भक्तौ इति अपि अस्ति तर्हि धातुद्वयमस्ति वृञ्जवर्णे इति स्वीकरणीयम् अस्माभिः वृङ्गसम्भक्तौ इति न स्वीकरणीयम् वृञ्जवर्णे स्वादिगणे उभयपदी धातु वृणोति इत्यपि रूपमस्ति वृणोते इत्यपि रूपमस्ति तर्हि तत्र एवमस्ति पश्यामः वयं तत्र वृत्त्यः इति शब्दः भवति वृत्त्यः वरणं कर्तुं योग्यः इत्यर्थे वृत्त्यः इति शब्दः वृत्त्यः इति शब्दः तत्र विशेषतया किमपि न करणीयमस्ति एतदेव पूर्वं यदा पूर्वम् अत्रापि भवति तत्र वृ धातु वृञ्जवर्णे इति वृ धातु तदनन्तरं क्यप् तदनन्तरं तत्र क्यप् भवति चेत् य इति अवशिष्यते ततः पुनः भवतां ह्रस्वस्य पितिकृति तुक् इति तुकागमः तर्हि तकारः भवति तत्र अवशिष्यते तदनन्तरं यत् भवति तदनन्तरं पुनः एवं मिलित्वा पुनः किं रूपं भवति वृत्त्य इति रूपं भवति तस्मात् सुप्रत्यये ऋत्वे विसर्गे वृत्त्यः इति रूपं भवति तत्र विशेषतया किमपि नास्ति यदा पूर्वं यदा अत्र ह्रस्वस्य प्रतिकृति तुक् इति सूत्रमस्ति किमर्थम् इति ह्रस्वान्त धातुः अस्ति अत्र वृ इति ह्रस्वः अस्ति तेन कारणेन अनन्तरम् अन्यत्र तु वृङ्गः तु वार्या इति भवति इति उक्तं वार्या इति तत्र केप् न भवति वृङ्गधातुः अस्ति चेत् वार्या इति शब्दः भवति वार्याः ऋत्विजः इति तत्र वृङ्गस्तु वार्याः अर्थात् तत्र ऋत्विजः अवश्यं भजनीयः इत्यर्थे वार्याः ऋत्विजः इति वार्याः ऋत्विजः इत्युक्ते ऋत्विजः ऋत्विजः अवश्यं भजनीयाः इत्यर्थे वृत्त्य तत्र किं रूपं भवति वार्याः इति भवति तत् कथं भवति वृ इति भवति वृ अनन्तरं ण्यत् नित् भवति खलु ण्यत् प्रत्ययः हलो कः कोलाहलः निरञ्जन भवान् अस्तु वृत्त्या मम भयम् अभवत् मम उपरि कोऽपि कुपितः वा यदा भवतां गृहेषु प्रातःकाले
प्रतिदिनं मम ध्वनिः भवति तर्हि अन्येषां निद्रासुखे कष्टं भवति तर्हि कोऽपि उत्थाय एषः वृद्धः प्रातःकाले किं जल्पनं करोति इति पृच्छति तथा मम संशयः जातः अस्तु नाम वृ या इति भवति एतस्य किमपि कार्यमेव नास्ति प्रातःकाले संस्कृतेन जल्पनं करोति उपविश्य अस्तु यथा वृ इति अस्ति तत्र वृ इति पश्यामः वृ इति धातु भवति तत्र नित् अस्ति खलु नित् अस्ति इति कृत्वा तत्र वृद्धिः भवति भवन्तः जानन्ति इदानीम् अचोञिणिति इति अत्र किं भवति अचोञिणिति इति तत्र वृद्धिः भवति तत्र वृ अनन्तरं वृ इति अभवत् वृद्धिः भवति चेत् किं भवति वृद्धिः भवति चेत् वार् वार् इति भवति वार् अनन्तरं य वार्य इति भवति पश्यतु तत्र अभवत् रूपम् अभवत् वार्याः इति रूपं भवति तत्र वार्य इति तत्र किमस्ति वार्य इत्यस्मात् कः प्रत्ययः जस् प्रत्ययः बहुवचनं प्रथमा बहुवचनरूपमस्ति इति कृत्वा तत्र वार्याः इति बहुवचनं कारणं ऋत्विजः इति बहुवचनशब्दः ऋत्विजः इति बहुवचनशब्दः इति कृत्वा अत्रापि तत्र किं भवति वार्या अस् अस् इति भवति तदनन्तरं पुनः वार्यास् सकारस्य ऋत्वे विसर्गे वार्यास् इति भवति न किं भवति वार्याः अस्तु नाम सकारस्य तत्र सकारस्य ऋत्वे वार्यास् इति भवति वार्यास् इति भवति राइट वार्यास् इति भवति सकारस्य सुप्रत्ययस्य सकारस्य ऋत्वे विसर्गे वार्याः किं भवति अस्तु नाम अस्तु वार्याः इति भवन्तः ज्ञातवन्तः अभवत् अग्रे इदानीम् एका चर्चा अस्ति इदानीं वयं पश्यामः टेक्स्ट् अस्माकम् अग्रे वयम् अग्रे गच्छामः तर्हि एतद् अभवत् वृङ्गस्तु ऋत्विजः इति भवति तदनन्तरं पुनः दृ धातु अस्ति दृ धातोः कथमस्ति आदृत्यः इति रूपमस्ति आदृत्यः आङ् उपसर्गपूर्वक दृङ् धातु तत्र अस्ति धातु दृङ् इति धातु अस्ति दृङ् धातोः विषयेपि एकवारं पश्यामः दृङ् आदरे इति तुदादिगणे धातु अस्ति तुदादिगणपठित धातुः दृङ् आदरे इति आत्मनेपदी आ उपसर्गपूर्वकमेव भवति अयं धातुः प्रायः आङ् यदा बहूनां धातूनाम् एवमपि नियमः अस्ति यदा इण् धातुः अस्ति अतिपूर्वकमेव भवति सामान्यतः एषः धातुः सर्वदा अयं धातुः प्रायः आङ् पूर्वकः एव प्रयुज्यते केवलं द्रियते इति प्रयोगः न भवति आद्रियते इति प्रयोगः भवति आद्रियते इति प्रयोगः भवति आद्रियते आद्रियते आद्रियन्ते इति प्रयोगः भवति तेन कारणेन तत्र एतद् एवं भवति तर्हि अत्र वयं पश्यामः इदानीम् अत्र किमपि नास्ति एतदपि पुरातन आदृत्य पूर्वं यथा कृतम् अस्माभिः तदैव रूपं भवति तत्र आ अनन्तरं दृ अनन्तरं क्यप् आदृय तत्र किं भवति आदृ या इति भवति एवं भवति आ उपसर्गपूर्वक दृ धातु तस्मात् क्यप् प्रत्ययः तदनन्तरं आ अनन्तरं दृ अनन्तरं तुकागमः त अनन्तरं यप् ठीक है पश्यतु एवं रूपं जातम् आदृत्य इति भवति आदृत्य आदरणीयः इत्यर्थे आदृत्यः इति प्रयोगः कस्मिन् अर्थे आदरणीयः आदरणीयः इत्यर्थे सः आदरणीयः इत्यर्थे आदृत्यः इति प्रयोगः भवति आदृत्यः इति प्रयोगः भवति सुप्रत्यये प्रथम अकृत्तद्धित समासस्य प्रातिपदिकसंज्ञा सुप्रत्यये ऋत्वे विसर्गे आदृत्यः इति रूपं भवति तदा भवति इदानीं तत्र सरलं रूपम् अग्रे गच्छामः अग्रिमं रूपमस्ति अस्माकं जुष्यः इति रूपमस्ति जुष्यः इति रूपं जुष्यः इति कथं भवति जुष्यः इति
तत्र जुषी जुषी प्रीति सेवनयोः इति धातुः अस्ति। कः धातुः? जुषी इति भवति। पश्यामः। पश्यतु, जुषी प्रीति सेवनयोः इति धातु। जुषी प्रीति सेवनयोः इति तुदादि आत्मनेपदी। पश्यतु, प्रीति टू सर्व, तुषति टू जुषते, टू सर्व, टू प्लीज, टू सैटिस्फाई, एतेषु अर्थेषु जुष धातोः प्रयोगः भवति। जुष इति भवति अनुबन्धलोपे। जुषते, जुषेते, जुषन्ते इति रूपं भवति। जुषि प्रीति सेवनयोः इति धातु। तत्र जुष्यः इति तत्र एवमस्ति। अर्थात् सेवनीयः इत्यर्थः। जुष्यः नाम सेवितुं योग्यः, सेवनीयः, अथवा किं वद प्रीतिं कर्तुं योग्यः इति सः प्रसन्नं कर्तुं योग्यः इत्यादि अर्थे यदा विष्णुः जुष्यः, हरिः जुष्यः इत्यादि एवं प्रयोगः भवति। तत्र एवमस्ति। अस्तु, तत्र एवं पश्यामः। तत्रापि किमपि वस्तुतः प्रक्रिया करणीया इति नास्ति। तत्र किमस्ति, तत्र जुष्यः इति केप्पु प्रत्ययः भवति। केप्पु प्रत्ययः भूत्वा तत्र किं भवति, तत्र जृ इति अस्ति। तत्र जुष धातु अस्ति खलु। जुष धातु अस्ति इति कृत्वा तत्र पितिकृति तुक् इति तु न भवति। तत्र जुष या जुष्य इति लेखनीयं नास्ति इति मन्ये। तत्र विशेषतया किमपि नास्ति। तथापि यदा मम आनन्दाय अहं लिखामि जुष, शकारः किमर्थम् आगच्छति? जुष इति भवति। तत्र जुष इति या, बस् तावदेव अस्ति, अन्यत् किमपि नास्ति। जुष या इति तदनन्तरं किं भवति, मिलित्वा जुष्य इति भवति। अनन्तरं तत्र सुप्रत्ययरुत्वे जुष्य इति भवति। तदनन्तरं सुप्रत्ययरुत्वे विसर्गे जुष्यः इति रूपं भवति। तावदेव अस्ति, अन्यत् तत्र विशेषतया किमपि वक्तव्यं नास्ति। इदानीं पश्यतु, तत्र एकः विषयः चर्चितः अस्ति। एषः विषयः द्रष्टव्यः अस्ति अस्माभिः। पुनः क्यपुक्तिः परस्यापि ण्यतो बाधनार्था इति वदति। तत्र एकः विषयः अस्ति। तत्र वयं पश्यामः, तत्र अस्माकं सूत्रमस्ति। इदानीम् अत्र एति स्तु व्रजुषः क्यप् इति अस्ति। तत्र वस्तुतः किमर्थं क्यप् इति, अत्र वदस्सुप क्यपि च क्यप् च इति सूत्रे क्यप् तु उक्तमस्ति। तत्र क्यप् उक्ते सति पुनः क्यप् किमर्थम् इति प्रश्नः। अर्थात् इतः भुवभावे में क्यप् का अनुवृत्ति अस्ति, क्यप् अनुवृत्ति अस्ति, हनस्था मध्ये क्यप् अनुवृत्ति अस्ति, तर्हि पुनः अत्र क्यप् किमर्थम्? यदा मात्रालाभं पुत्रोत्सवं मन्यन्ते वैयाकरणाः इति अस्ति। अर्थात् एकः मात्रालाभः अपि पुत्रोत्सवः इव अस्ति वैयाकरणानां। तर्हि तथा अस्ति चेत् पुनः क्यप् इति किमर्थं? पुनः इतोपि पुनः किमर्थं? पूर्वसूत्रात् अत्र अनुवृत्ति शक्या आसीत् खलु। तर्हि किमर्थं पुनः अत्र क्यप् इति तस्मिन् विषये उक्तं? पुनः तत्र क्यप् इति किमर्थम् इत्युक्ते तत्र परस्यापि ण्यतो बाधनार्थम्। इदानीं परः अग्रे तत्र एकः ण्यत् प्रत्ययः विधीयते। ओर आवश्यके इति एकं सूत्रमस्ति। अग्रे ओर आवश्यके इति सूत्रमस्ति। तत्र उकारान्त धातूनां तत्र किं भवति, तत्र उकारान्त धातूनां ण्यत् प्रत्ययः विधीयते। तदेव यदा यत्र यत्र विप्रतिषेधे परं कार्यम् इति अस्ति, तर्हि यत् परं ण्यत् अस्ति तेन एतद् भवति, तत्र ण्यत् भवितुम् अर्हति। तस्य बाधनार्थम् अत्र किं कृतमस्ति, क्यप् प्रत्ययस्य विधानम् इति सूत्रं दर्शयामि। ओर आवश्यके इति सूत्रम् पश्यतु। ओर आवश्यके इति 31129। इदानीं वयं स्मः 31109। अस्माकम् इदानीं एतिस्तु इति सूत्रमस्ति 31101 अस्ति। एतत् सूत्रमस्ति
3:1:125 इति सूत्रमस्ति, परसूत्रमस्ति। अस्मिन् सूत्रे किं वदति? अत्र उवर्णान्तात् धातोः ण्यत् प्रत्ययः भवति आवश्यके द्योत्ये। यत्र आवश्यकं यदि द्योतितं भवति तर्हि तत्र उवर्णान्तात् धातोः किं भवितुम् अर्हति? ण्यत् प्रत्ययः भवितुम् अर्हति। ण्यत् प्रत्ययः विधीयते आवश्यके द्योत्ये। परन्तु एष आवश्यके द्योत्ये उवर्णान्त अन्येभ्यः धातुभ्यः भवतु, स्तु इति धातोः न भवेत् इति दर्शयितुं स्तु इति धातोः आचार्यः तत्र एकम् उदाहरणं ददाति। पश्यतु तत्र किम् उदाहरणं ददाति पश्यतु, एकम् उदाहरणं दर्शयति। अवश्यस्तुत्यः इति उदाहरणं पश्यतु। अवश्यस्तुत्यः इति अस्ति। अवश्यस्तुत्यः इत्यनेन किं भवति? अन्यथा किं भवति स्म? इदानीम् आवश्यक अर्थः अस्ति अवश्यम् इति, अनन्तरम् उवर्ण धातुः अस्ति स्तु इति। तर्हि निश्चयेन तत्र किं भवितुम् अर्हति स्म? तत्र केप्पु ण्यत् भवितुम् अर्हति स्म। कारणम् आवश्यके अर्थे उवर्णान्त धातोः ण्यत् भवति इति अत्र अस्ति। पश्यतु, अवश्यं भावः आवश्यकम्, उवर्णान्तात् धातोः ण्यत् प्रत्ययः भवति आवश्यके द्योत्ये इति अस्ति। यदा पश्यतु तत्र लू धातोः लाव्यम् इति रूपं भवति। पूज्यपवने पू धातु पाव्यम् इति रूपं भवति। तर्हि एवमेवं तत्र स्तु धातोः स्थाव्यम् इति रूपं भवति स्म। तन्न भवेत् इत्यर्थे आचार्यः तत्र विशेषतया पुनः केप्पु प्रत्ययः प्रयुक्तः आचार्येण, अन्यथा तद् व्यर्थमस्ति, अन्यथा तत्र व्यर्थता अस्ति। अर्थात् एकवारं यदा तत्र पूर्वसूत्रे तत्र वद सुपि केप् च इति सूत्रे केप्पु प्रत्ययः निर्दिष्टः, तदनन्तरं तस्य अनुवृत्तिः चलति, तदनन्तरं पुनः केप्पु प्रत्ययस्य सर्वदा अस्माकं नियमः अस्ति, सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र, अनुवृत्तिः तु भवत्येव। तर्हि अनुवृत्तौ सत्यां पुनः किमर्थं तत्र केप्पु प्रयोगः इत्युक्ते तस्य आशयः एतस्य तदेव बाधकबाधनार्थम् इत्युच्यते। किमस्ति? बाधकबाधनार्थम् इति। वस्तुतः तत्र किमस्ति? केप्पु भवितुम् अर्हति, तत्र केप्पु विहितं, तस्य पुनः ण्यत् भवति, तस्य ण्यतः बाधनार्थं तत्र केप् अस्ति। तत्र बाधकबाधनार्थम् इति। तत्र एक्चुअली स्तु धातु स्वरान्त धातु अस्ति, तेन यत् भवितुम् अर्हति, अचो यत् इति, तस्य बाधा भवितुम् अर्हति, पुनः स्तु अपि अस्ति केप् अपि अस्ति। तर्हि तत्र बाधकबाधनार्थं तत्र एषः तत्र बाधनार्था इति उक्तिः। तत्र तेन किं भवति? अवश्यस्तुत्यः इत्यत्र ओर् आवश्यके इति ण्यत् न भवति, तत्र किं भवति? एतेन सूत्रेण केप्पु भवति। एति स्तु इति सूत्रेण अत्र केप्पु भवति, तेन अवश्यस्तुत्यः इति रूपं भवति। स्तुत्यः इति रूपं भवन्तः जानन्ति, स्तुत्यः इति रूपं भवन्तः जानन्ति, तेन कारणेन तत्र तस्य प्रक्रिया इति अवश्यं स्तुत्यः इत्यर्थे अवश्यस्तुत्यः इति प्रयोगः। तत्र ओर् आवश्यके इति सूत्रेण यत् ण्यत्तु प्रत्ययः भवितुम् अर्हति स्म, तस्य बाधनार्थम् अत्र कृप् प्रत्ययः विशेषतया प्रयुक्तः इति तस्य आशयः। एतावदेव तत्र विवरणं कर्तव्यमस्ति। अग्रे गच्छामः। अग्रिमम् एकं वार्तिकं शंसि दूहि गुहिभ्यो वा इति। वस्तुतः एतद् वार्तिकं भाष्ये तु न दृश्यते। एतद् वार्तिकं भाष्ये तथा नास्ति। किमर्थम् इति तत्र चर्चा नास्ति। तत्र शंसि दुहि गुहिभ्यो वा इति वक्तव्यम् इति अस्माभिः योजनीयं भवति, इति वक्तव्यम् इति अध्याहार्यम्। अर्थात् शंसि दुहि गुहिभ्यो वा इति वक्तव्यम् इति अस्माभिः अध्याहार्यं। वार्तिकमस्ति, काशिकायां दृष्टं वार्तिकम् एतत्, काशिका ग्रन्थे दृष्टं वार्तिकम् एतत्। पश्यामः वयं कुत्र अस्ति अस्माकं किं सूत्रं चलति। ह्रस्वस्य पितिकृति तुक् अस्ति खलु, सूत्रसङ्ख्या का अस्ति? किञ्चित् वयम् अग्रे गतवन्तः।
2858 2858 अस्तु अस्तु अहं करिष्यामि। ह्रस्वस्य प्रतिकृति तुक् इति सूत्रं दृश्यते अत्र पश्यतु। तत्र एवमस्ति ह्रस्वान्तधातोः काशिकां पश्यामः। अस्तु नाम ह्रस्वस्य किमिति अस्तु तत् पूर्वसूत्रस्य वयं कौमुदी फॉलो कुर्मः। शंसि दुहि गुहिभ्यो वा इति काशिका वार्तिकं। तर्हि स्पष्टमस्ति तत्र वार्तिकार्थः तु स्पष्टः अस्ति। वार्तिके तु वार्तिकं तु किं वदति एतेभ्यः धातुभ्यः कैः तत्र के धातवः तत्र सन्ति शंस दुह अनन्तरं गुह एतेभ्यः धातुभ्यः विकल्पेन क्यप्पु प्रत्ययः भवति इत्यर्थः। अर्थात् शंस दुह गुह तत्र किमपि कोऽपि प्रश्नः आसीत् ह्यः गणे तत्र पश्यतु अत्र इकारः योजितः अस्ति सर्वत्र। इस्तिपौ धातुनिर्देशः इति तत्र इस्तिपा धातुनिर्देशः इति अस्ति कुत्रचित् तिप् उपयुज्य धातुनिर्देशः क्रियते आचार्येण अन्यथा इ उपयुज्यापि तत्र धातुनिर्देशः क्रियते शंसि दुहि गुहि इत्यादिकं भवन्तः पश्यन्तु। तत्र एवमस्ति तत्र अन्यथा यदा केप्पु प्रत्ययः भवति यदि केप्पु प्रत्ययः नास्ति तर्हि तत्र विकल्पे वैकल्पिकं रूपम् अपरं रूपमस्ति हलोर्ण्यत् इति। सर्वे हलन्तधातवः शंस दुह गुह इति हलन्तधातवः। हलन्तधातवः इत्युक्ते यदि केप्पु प्रत्ययः न तर्हि कः प्रत्ययः भवति ण्यत् प्रत्ययः भवति ऋहलोर्ण्यत् इति। तेन तत्र रूपद्वयं भवति। तत्र शस्यम् अनन्तरं शंस्यम् इति तत्र रूपद्वयं भवति। शस्यम् इत्यपि अस्ति शंस्यम् इत्यपि अस्ति। तत्र एवमस्ति तत्रापि किञ्चित् तत्र द्रष्टव्यमस्ति अस्माभिः। मूलधातुः अस्ति क्षम्यतां शंस धातु शंसु इति वस्तुतः मूलतः शंसु इति धातुः अस्ति। शंसु इति धातुः अस्ति। धातुमेकवारं पश्यामः। पश्यतु एवं धातुः अस्ति। मूलधातुः अस्ति शंसु स्तुतौ इति अस्ति। तत्र नकारस्य अनुस्वारः भवति। अनुस्वारस्य पुनः नकारस्य अनुस्वारः भूत्वा तत्र पुनः शंस इति भवति। तत्र अस्मिन् धातौ औपदेशिकस्वरूपे नकारः विद्यते परन्तु प्रक्रियायां नश्चापदान्तस्य झलि भवन्तः द्रष्टुं शक्नुवन्ति। तत्र पूर्णविवरणमस्ति। नश्चापदान्तस्य झलि इति नकारस्य अनुस्वारादेशः भवति। येन अन्तिमरूपेषु सर्वत्र अनुस्वारः एव श्रूयते न हि नकारः इति। शंसति शंसतः शंसन्ति इति रूपमस्ति। इति तस्य स्वरूपमस्ति धातोः। मूलतः शंसु इति न अस्ति। तत्र न अस्ति। तस्य नपदान्तात् इति अनुस्वारः भवति शंस इति। प्रयोगे तु शंस इति दृश्यते। मूलतः धातु शंसु अस्ति। तत्र एवमस्ति शंस धातोः किं भवति शंसि दुहि गुहिभ्यो वा इति वार्तिकेन केप्पु प्रत्ययः भवति। केप्पु प्रत्ययः भवति। तत्र एवमस्ति केप्पु प्रत्ययपक्षे एकं सूत्रमस्ति अनिदितां हल उपधायाः किङिति इति एकं सूत्रमस्ति। तेन सूत्रेण तत्र किं भवति तत्र एतस्य लोपः भवति। कस्य लोपः भवति अनुस्वारस्य। तत्र पश्यामः तत् सूत्रं पश्यामः एकवारं। तदेतावत्पर्यन्तम् अस्माकं चर्चायां न आगतं। तेन अनिदि पश्यामः। अनिदितां हल उपधायाः किङिति इति सूत्रम्। एतेन सूत्रेण किं भवति इति पश्यामः। पश्यतु हलः अङ्कस्य उपधायाः किङिति न लोपः इति अस्ति। न इति अस्ति खलु तत्र अनिदिताम् अनिदित् न इदित् अनिदित् अनिदित् इदित् न भवेत्। तादृश धातु न इदित् अनिदित् इति अस्ति। हलन्तस्य अङ्गस्य उपधालन्त धातु उपधा नकारस्य
कित् प्रत्यये परे ङित् प्रत्यये परे च लोपः भवति इति अस्ति। तत्र लोपः भवति इति अस्ति। कित् प्रत्यये ङित् प्रत्यये परे च लोपः भवति इत्युक्ते अत्र नकारस्य लोपः भवति। अत्र वयं पश्यामः शंस इति अस्ति। तर्हि शंस इति अस्ति चेदपि भवता किं ज्ञातव्यमस्ति? एतद् शन इति एव ज्ञातव्यमस्ति। श एकवारं पश्यामः। किञ्चित् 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 अन्तः गत्वा द्रष्टव्यं भवति। श श न स इति अस्ति खलु। श न स इति शंस इति अस्ति। शंस इति अस्ति। तर्हि अनन्तरं पुनः क्यप् तत्र या भवति क्यप् रैट्। तर्हि अत्र किं भवति? अत्र धातुः अस्ति इदित् नास्ति। अनन्तरं अन्ते तत्र किमस्ति? हलन्त धातुः अस्ति। तर्हि कित् ङित् प्रत्यये परे इति कित् प्रत्ययः परे अस्ति। क्यप् अस्ति एषः प्रत्ययः। तर्हि किं भवति? अत्र नकारस्य लोपः भवति। लोपः भवति चेत् किं भवति? शस इति शस इति भवति। शस अनन्तरं किं भवति? या इति भवति। शस या इति भवति। शस या कित् ङित् अस्ति इति कृत्वा तत्र शस या इति भवति। शस या भूत्वा तदनन्तरं पुनः शस्य इति रूपं भवति। एकं रूपम् अस्ति शस्य इति रूपं भवति। पश्यतु, शस्य इति रूपं भवति। तस्मात् सुप्रत्यये अमादेशे पूर्वरूपे शस्यम् शस्यम् इति रूपं भवति। एवं रूपं भवति। शस्यम् इति एकं रूपं भवति। एतदस्ति। तर्हि शस्यम् इति प्रथमं रूपं भवति एतेन वार्तिकेन। शस्यम् इति रूपं भवति। तदनन्तरं पुनः अपरं रूपं भवति। द्वितीयं रूपं तत्र भवति शंस्यम्। शंस्यम् इति द्वितीयं रूपं भवति। तत्र पश्यतु, शस्यम् इति एकं रूपं, शंस्यम् इति अपरं रूपं। तत्र किमस्ति? शस्यम् इति शंस्यम् इति। शंस्यम् इति किमपि नास्ति। तत्र शंसु इति भवति, ततः क्यप् प्रत्ययः भवति, शंस्यम् इति रूपं भवति। तत्र शंस्यम् इति अपरं रूपं भवति। तत्र प्रातिपदिकसंज्ञा अनन्तरं क्यप् प्रत्ययः भवति। यदा पक्षे नेत् प्रत्ययः भवति, नेत् प्रत्ययः भवति चेत् नकारस्य लोपः न भवति। तत्र शंस्य इति रूपं भवति। तावदेव तत्र वक्तव्यमस्ति। दुह्यं दोह्यं तत्र केवलं धातुं पश्यामः, प्रक्रियायाः आवश्यकता नास्ति। तत्र धातुः अस्ति दुह् धातोः क्यप् प्रत्ययः भवति। तत्र दुह् इति धातु दुह् धातु भवति। दुह् धातु भवति चेत् किं? दुह् धातु प्रपूरणे कुत्र गतं? क्षम्यताम्, अत्र पश्य। दुह् धातु दुह् प्रपूरणे इति धातु अस्ति। यदा गोदोहनं दोहनार्थे दोहनं करोति, दोग्धि दुग्धः दुहन्ति इति दुह् धातु प्रपूरणे इत्यर्थे दुह् धातोः प्रयोगः। दुह् धातोः क्यप् प्रत्यये दुह्यम् इति रूपं भवति। अनन्तरं दुह् धातोः ण्यत् प्रत्यये तत्र दुह् इति प्रपूरणे तत्र क्यप् प्रत्ययः भवति। तत्र वस्तुतः पुगन्धलघूपधस्य इति एकसूत्रेण तत्र गुणः भवितुम् अर्हति, परन्तु किङ् इति च इति सूत्रेण तस्य निषेधः भवति। तेन कारणेन तत्र दुह्यम् इत्येव रूपं भवति। तत्र दुह् इति भवति, अनन्तरं या भवति, तदनन्तरं मिलित्वा तत्र दुह्य इति रूपं भवति। तत्र कित् अस्ति इति कृत्वा गुणः न भवति, दुह्य इति रूपं भवति। दुह्य इति रूपात् तत्र किं भवति? सुप्रत्यये पूर्वरूपे अमादेशे पूर्वरूपे तत्र दुह्यम् इति रूपं भवति। तदनन्तरं पुनः ण्यत् प्रत्ययः भवति चेत् तत्र पुगन्धलघूपधगुणः तु भवत्येव। तेन कारणेन तत्र दोह्यम् इति रूपं भवति। यदा ण्यत् प्रत्यये यदा दुह् अनन्तरं ण्य य इति भवति, एतत् ण्यत् प्रत्ययः। ण्यत् प्रत्यये तु तत्र किं भवति? गुणः भवति। तर्हि दोह इति रूपं भवति। दोह इति
दोह इति भवति, अनन्तरं या भवति, तदनन्तरं मिलित्वा दोह्य इति रूपं भवति। दोह्य इति तत्र प्रातिपदिकं भवति। दोह्य इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये रुक्ते विसर्गे सुप्रत्यय अमादेशे पूर्वरूपे दोह्यम् इति तत्र रूपमस्ति। इति दुह्यम् इत्यपि अस्ति, दोह्यम् इत्यपि अस्ति। दोहनार्थं योग्यम् इत्यर्थे दोहनार्थं योग्यम् इति अस्ति। एवमेव गुह धातु अस्ति। गुह धातोः एवं रूपमस्ति। रूपं न वदामि, केवलं धातुपरिचयं कृत्वा वयं गच्छामः। धातुपरिचयः तु अनिवार्यमस्ति। गुह संवरणे इति धातु, मूलधातु अस्ति गुह। गुहु संवरणे इति उभयपदी अस्ति। गुहु संवरणे इति स्वरित इत्यस्ति, स्वरित इत्यस्ति। गुहु इति अन्तिमवर्णः, उकारः स्वरित इत्यस्ति, स्वरित इत्यस्ति इति कृत्वा गुहु संवरणे इति, अर्थात् तथा अस्ति। गुहति, गुहतः, गुहन्ति इत्यपि रूपमस्ति। गुहते, गुहेते, गुहन्ते इत्यपि रूपमस्ति। तस्मात् क्यप् प्रत्ययः भवति चेत् गुह्यम् इति रूपं, तस्मात् ण्यत् प्रत्ययः भवति चेत् गोह्यम् इति रूपं। गोह्यम् इति रूपं। तत्र पुगन्ध लघुपथस्य इति सूत्रं स्मर्तव्यं। पुगन्ध लघुपथस्य इति सूत्रेण गुणः भवति। तावदेव अस्ति तत्र। इदानीं भाष्ये तु नास्ति एतत् सूत्रम्। एतत् सूत्रं तु भाष्ये नास्ति, तदुक्तं पूर्वमेव। तर्हि भाष्ये नास्ति चेत् तत्र कथम् एतस्य सिद्धता भवति इति। सामान्यतः वयं वार्तिकं कुतः स्वीकुर्मः? भाष्यात्। भाष्यात् वयं स्वीकुर्मः, भाष्यप्रमाणमस्ति। यदि भाष्ये वार्तिकं नास्ति चेत् कुतः स्वीकुर्मः इति चेत् तत्र एवं वयं पश्यामः, आचार्यः शंस इति धातोः विषये क्यप्पपि भवति, ण्यत्तपि भवति इति विषये प्रमाणं दृश्यते। कारण क्यप्प विषये स्वयं पाणिनिना प्रयोगः कृतः। पश्यतु, प्रशस्यस्य श्रः इति सूत्रं प्रमाणं। तत्र सूत्रे शस्य इति शब्दस्य प्रयोगः कृतः अस्ति। पश्यतु, शस्य एतदेव अत्र शस्यम् इति अस्ति। प्रशस्यस्य श्रः इति सूत्रे आचार्यः शस्य शब्दस्य प्रयोगं कृतवान्। तेन शंस धातोः क्यप् प्रत्ययः भवति इति प्रमाणम्। अपरं सूत्रम् ईडवन्द वृशंस दुहाम्यतः इति सूत्रम्। तस्मिन् सूत्रे अपि आचार्यः शंस इति प्रयोगमपि कृतवान् अस्ति। तर्हि शंस्य, शंस इत्यादि प्रयोगः तु अस्ति। कुत्र? तत्र ण्यत् प्रत्यय विधायक सूत्रमस्ति, तदपि अस्ति। अर्थात् शंस धातोः विषये किञ्चित् प्रमाणं तु प्राप्नोति। कुतः? अष्टाध्यायी ग्रन्थः, महाभाष्ये तु नास्ति एव। एतस्य वार्तिकस्य शंसि दुहि गुहिभ्यो वा इति वार्तिकस्य प्रमाणं काशिकायां दत्तमस्ति इति सत्यं, परन्तु भाष्ये नास्ति। भाष्ये नास्ति चेत् पुनः किं प्रमाणम् इति चेत् शंस धातु विषये तत्र प्रशस्यस्य श्रः ईडवन्द वृषं शंस दुहाम्यतः इति प्रमाणद्वयं सूत्रद्वयबलात् शंसेः सिद्धम्। अर्थात् शंसेः तु प्राप्नोति, प्रमाणं प्राप्नोति, बलेः सिद्धम्। इतरयोस्तु मूलं मृग्यम् इति उक्तवान्। आचार्यः अपि हस्तम् उपरि कृतवान्। अहमपि न जानामि इति सिद्धान्तकौमुदीकारः। इतरयोस्तु मूलं मृग्यम्। मृग्यम् इत्युक्ते अन्वेष्टव्यम् इत्यर्थः। मृग्यम् इत्यस्य कः अर्थः? मृग्यम् इत्युक्ते अन्वेष्टव्यम्। इदानीं कारणं तस्य तत्र कुत्र अस्ति इति इदानीम् अहमपि न जानामि इति किञ्चित् भिन्नवाक्यैः प्रकारान्तरेण कौमुदीकारः उक्तवान्। इतरयोस्तु मूलं मृग्यम् इति। मृग्यम् इति अन्वेष्टव्यं, तच्चिन्त्यम् इति वदति, तच्चिन्त्यम् इति। अस्तु नाम इति तद्वार्तिकं समाप्तम्। एतत् सूत्रं किञ्चित् दीर्घमस्ति, सूत्रद्वयं मिलित्वा। तेन कारणेन किञ्चित् इतोपि तत्र विषयः अस्ति। आङ् पूर्वाद् अञ्जेः संज्ञायाम् उपसङ्ख्यानम् इति अत्र वार्तिकं। तत्र एवं वार्तिकमस्ति, पश्यामः। अञ्जु व्यक्ति म्रक्षणादिषु इति तत्र
व्यक्तिवचने इति तत्र पश्यामः आङ् पूर्वाद अञ्चेः आङ् पूर्वाद अञ्चेः इति अस्ति आङ् पूर्वक अञ्ज धातोः सप्ज्ञार्थे किं भवति सप्ज्ञायां केप्पु प्रत्ययः भवति उपसंख्यानम् इत्यर्थः आङ् पूर्वक अञ्ज धातोः सप्ज्ञार्थे किमस्ति केप्पः उपसंख्यानं कर्तव्यम् इत्युक्ते केप्पु प्रत्ययः भवति इत्यर्थः एतदपि ण्यतं बाधितुम् अस्ति अञ्च धातोः यदा ऋहलोर्ण्यत् इति ण्यत् भवितुम् अर्हति तस्य बाधनार्थं तदस्ति अत्र अञ्जु इति ऊदित् धातु अस्ति तदेव तत्र अग्रे वदति अञ्जु इति धातु अत्र विषयः अस्ति अञ्जेः इत्युक्ते तत्र अञ्जु इति धातु स्वीकरणीयः पश्यामः अञ्जु इति धातु अस्ति अञ्जु अञ्जु इति पश्यतु अत्र एतत् धातु अस्ति अञ्ज इति भवति अञ्जु व्यक्तिम्रक्षण कान्तिगतिषु इत्यर्थे अस्ति एतेषु अर्थेषु एतस्य प्रयोगः भवति तत्र म्रक्षण इति शब्दः आगतः अस्ति इदानीं तु न स्मरामि अहं कान्ति तु कान्ति अस्ति गति तु गति अस्ति अनन्तरं व्यक्ति इति विवेचनम् इत्यर्थे अस्ति भवन्तः द्रष्टुं शक्नुवन्ति म्रक्षणम् इति अमरकोशे कुत्रचित् अञ्जु व्यक्तिम्रक्षण कान्तिगतिषु इति अस्ति तर्हि तत्र एवमस्ति पश्यामः वयं तर्हि एवम् अनति अङ्क्तः अञ्जन्ति इति भवति तत्र रूपम् एषः धातुः अस्ति अत्र विषयः इति आचार्यः तत्र अञ्जु व्यक्तिम्रक्षणादिषु इति बाहुळकात् करणे केप् बाहुळकात् करणे इति तत्र वैकल्पिकमस्ति तत्र करण बाहुळकमस्ति इति कृत्वा तत्र करणार्थे भवति बाहुळकम् इति क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति क्वचित् विभाषा क्वचित् अन्यदेव इति वयं जानीमः तर्हि क्वचित् अन्यदर्थे अस्ति वस्तुतः भावार्थे कर्मार्थे भवति कृत्यप्रत्ययः परन्तु अत्र तु करणार्थे प्रयुज्यते एषः विषयः करणार्थे अस्ति इति बाहुळकात् करणे केप् इति अस्ति बाहुळकात् करणे केप् बाहुळकमस्ति अर्थात् तत्र क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति भवति क्वचित् अन्यदेव इति अन्यार्थे भवति कृत्यप्रत्ययः भावार्थे कर्मार्थे भवति अत्र तु करणार्थे अस्ति तर्हि इदानीं वयं प्रक्रियां पश्यामः तत्र अञ्ज इति अस्ति मूलधातु अञ्जु इति अञ्ज इति भवति तत्र नकारः अस्ति भवन्तः जानन्ति तत्र पुनरेकवारं पश्यतु अञ्जु इति अस्ति खलु अत्र नकारः अस्ति चेत् तत्र किं भवति अ इति भवति तत्र केप् प्रत्ययः भवति केप् प्रत्ययः भूत्वा तत्र पुनः अग्रे नलोपः भवति अञ्ज धातु भवति प्रक्रियां पश्यामः तत्र आसमन्तात् अज्यते अनेन इति आज्यम् इत्युक्ते घृतम् आज्यते अनेन इति तत्र आ उपसर्गपूर्वक अञ्ज धातु अस्ति आज्यम् इत्यत्र प्रक्रियां पश्यामः आ उपसर्गपूर्वक आ इति उपसर्गः आ न ज इति धातु अञ्ज धातु अञ्जु इति अस्ति तत्र उकारः इति भवति भवतु य भवति आ अञ्ज य इदानीं भवन्तः स्मरन्तु पूर्वं सूत्रम् अस्माभिः दृष्टम् अनिदिदां हल उबधायाः किङिति इति सूत्रं वयम् इदानीं पठितवन्तः
अनितितां हल उपधायाः किङिति इति सूत्रेण किं भवति अत्र नकारस्य लोपः भवति तर्हि आ अनन्तरम् अज् इति भवति खलु अज् इति भवति अज् तदनन्तरं पुनः य इति भवति पश्यतु तत्र सवर्णदीर्घे आ ज्य इति भवति आज्यम् इति अस्ति तस्मात् सुप्रत्ययः सुप्रत्ययस्य पुनः अमादेशः अमादेशः अमादेशे तत्र किं भवति आज्य आ म इति अमादेशः पूर्वरूपे एकादेशे आज्यम् इति रूपं भवति आज्यम् इति एवं रूपसिद्धिः भवति आज्यम् इत्युक्ते घृतम् इति अर्थः घी घृतम् इति अर्थः आज्यम् तस्य किमर्थं तत्र आ अज्यते अनेन इति आसमन्तात् पूर्णम् आ इति समन्तात् इति आसमन्तात् अज्यते अनेन इति आज्यम् इति भवति अज्यते अनेन इति तत्र आज्यम् इति तावदेव तत्र वक्तव्यमस्ति अहं पश्यामि इदानीं तत् सः विषयः अस्तु इदानीम् एतत् किञ्चित् दीर्घम् इदानीं किञ्चित् वयं श्वासोच्छ्वासं सम्यक् कर्तुं शक्नुमः दीर्घं विवरणं समाप्तं ह्रस्वस्य पितिकृतितुक् वस्तुतः ह्रस्वस्य पितिकृतितुक् इति बहु निरुपद्रवं सूत्रं लघुसूत्रं तस्य लघुकार्यमेव अस्ति वस्तुतः इदानीं कृतचर्चा वस्तुतः एतस्य सूत्रस्य चर्चा आसीत् कस्य एतिस्तुषा जुषः क्यप् इति तस्य आसीत् तदिदानीं दीर्घं विवरणम् आसीत् तदा इदानीं समाप्तम् अस्ति इदानीं वयम् अग्रे गच्छामः ऋदुबधाच्छा क्लृप्पि चिते श्रुतेः इति अग्रिमं सूत्रमस्ति तत्र 2 8 5 9 किमर्थम् एवं भवति सूत्रं पश्यतु अग्रिमं सूत्रं ऋदुबधात् इति अस्ति खलु ऋदुबधात् च अक्लिपि श्रुतेः इति सूत्रं तत्र ऋदुबधात् च अक्लिपि श्रुतेः इति सूत्रं ऋदुबधात् च अक्लुपि श्रुतेः इति त्रिपदं सूत्रमस्ति ऋतुबधात् इति अस्ति ऋतुबधात् इत्युक्ते ऋत् ह्रस्वकारः ऋत् उबधा यस्य सः ऋत् उबधा यस्य सः इति ऋतुबधः तस्मात् ऋतुबधात् इति पञ्चमी तस्मात् इति ऋतुबधात् इति पञ्चमी तदनन्तरं तत्र द्वन्द्वसमासः अस्ति क्लृपि श्रुतिः इति क्लृपि क्लृप् श्रुति क्लृप् धातु श्रुत धातोः तत्र समाहारद्वन्द्वः क्लृपि श्रुतिः इति तत्र न क्लृपि श्रुतिः इति अक्लृपि श्रुतेः इति तत्र ताभ्याम् अक्लृपि श्रुतेः इति पञ्चमी एकवचनं तस्मात् इत्यर्थः न क्लिपिच्युतेः इति अक्लिपिच्युतेः तं त्यक्त्वा इत्यर्थः अर्थात् ऋकारान्त धातोः इति तत्र ऋकारान्त धातोः इति क्यप् इति अनुवृत्ति अस्ति क्यप् इति अनुवर्तते क्यप् अनुवृत्ति अस्ति अग्रे वयं पश्यामः वद सुबि क्यप्च इति तत्र क्यप् अनुवर्तते पूर्वसूत्रेपि अस्ति तदनन्तरं कृत् प्रत्ययः कृततिङि इति अभवत् प्रत्ययः परश्च इत्यादि सर्वविषयाः आगताः तत्र ऋकार उपधाद् च इति अस्ति तत्र किमस्ति सूत्रार्थः मनोरमायां पश्यामः मनोरमाकारः न सिद्धान्तकौमुदी तु तत्र सूत्रम् अर्थः नास्ति ऋदुबधात् च इति उक्तमस्ति इत्युक्ते क्लृप् श्रुति श्रुत् एतत् धातुद्वयं त्यक्त्वा तदेव न
अक्लिपि श्रुतेः इति अस्ति। अर्थात् एतत् धातुद्वयं दत्वा ऋकारोपथ ह्रस्वऋकारः ह्रस्वऋकारोपथ धातुभ्यः केप् प्रत्ययः भवति इति अर्थः। पश्यतु, ऋकारोपधात् च धातोः ऋकारोपधात् च धातोः अर्थात् यस्य धातोः उपधायां ऋकारः अस्ति तस्मात् धातोः केप् प्रत्ययः भवति। परन्तु धातुद्वयं त्यक्त्वा क्लृप् श्रुत् इति धातुद्वयं त्यक्त्वा, कारण उभयत्रापि उपधायां ऋकारः अस्ति। ऋकारः इति रलयोरभेदः, ऋ वर्णयोर्मितः सावर्ण्यं वाच्यम् इति कृत्वा रेफस्य कृते यः नियमः भवति सः नृ वर्णस्यापि भवति। तेन कारणेन क्लुप् इत्यत्रापि किं न भवति, ऋकार उपध इत्येव गणनीयः अस्ति। सः ऋकार उपध इत्येव गणनीयः अस्ति। ऋ वर्णयोर्मितः सावर्ण्यं वाच्यम् इति अस्ति। तत्र ऋ इति, तर्हि क्लुप् इति धातुं त्यक्त्वा श्रुत् इति धातुं त्यक्त्वा अन्य ऋतुपध धातोः किं भवति, केप् प्रत्ययः भवति इति। केप् प्रत्ययः भवति। तस्य वयं पश्यामः। क्लुपित् श्रुत्योः इति तत्र उदाहरणमस्ति, उदाहरणद्वयं दत्तमस्ति, तद् वयं पश्यामः। किमस्ति तद्, तत्र कः धातुः अस्ति, प्रथमधातुः अस्ति। प्रथमधातुः दत्ता अस्ति वृत् धातु, मृतुवर्तने इति धातु। मृतुवर्तने इति धातु अस्ति। मृतुवर्तने इति धातोः तत्र केप् प्रत्ययः भवति। पश्यतु, मृतुवर्तने, भवन्तः जानन्ति वर्तते वर्तेते वर्तन्ते इति रूपमस्ति। अयं धातु आत्मनेपदी अस्ति, परन्तु भ्यभ्यो लुङि इत्यनेन लुङ् लकारस्य विषये कुत्रचित् तत्र तस्यानेन सूत्रेण स्याविकरणप्रत्यये परे सन् प्रत्यये परे च अस्य परस्मैपदस्य रूपाणि सन्ति। भिन्नः विषयः इदानीं तत्र चर्चायाः विषयः नास्ति। वृतधातोः केप् प्रत्ययः, वृतधातु, तस्मात् केप् प्रत्ययः भवति। तदनन्तरं पुनः एतत् प्रक्रिया इदानीं करणीया नास्ति, अहं जानामि। व्रया तदनन्तरं वृत्त्या इति रूपं भवति। वृत् या वृत्त्या सुप्रत्यये वृत्त्यः इति अस्ति खलु, वृत्त्यम् इति नपुंसकलिङ्गे अस्ति। तर्हि सुप्रत्यये तत्र वृत्त्यम् इति रूपं भवति। सुप्रत्यय अमादेशे पूर्वरूपे वृत्त्यम् इति रूपं भवति। एवमेवम् अपरमपि एकम् उदाहरणं तत्र दत्तमस्ति, तदस्ति वृत्त्यम् इति रूपमस्ति। उभयत्रापि गुणः न भवति, केप् प्रत्ययः अस्ति। पुगन्तलघुपथस्य इति गुणः भवितुमर्हति, परन्तु कित् ङित् प्रत्ययः परे अस्ति इति कृत्वा तत्र गुणः न भवति। अस्तु नाम तत्र इदानीम् अग्रिम एकधातुमपि पश्यामः। कः धातुः अस्ति, वृथ धातुः अस्ति। वृथ धातु वृथवृद्धौ इति धातुः अस्ति। वृथवृद्धौ इति वर्धते वर्धेते वर्धन्ते इति रूपमस्ति। तत्र पश्यन्तु भवन्तः, वर्धते वर्धते आत्मनेपदी धातुः अस्ति। वृथुवर्धने इति वृद्धौ। तर्हि एतस्मात् वर्ध्यम् इति रूपं भवति। वर्ध्यम् इति रूपं भवति। तत्र जलप्रयोजनमस्ति। क्लिबिचित्योः इति कथं रूपं, कथं तस्य इति, तस्मिन् विषये वयम् इदानीं श्वस्तनवर्गे एतस्य सूत्रस्य अपरभागस्य वयं चर्चां कुर्मः।